नारायणं देवं सच्चिदानन्दसद्गुरुम् अज्ञानतमनाशाय वन्दे सर्वात्मकं रविं सूर्यादित्यसद्गुरवे नमः स्वाहा सवितृसूर्यनारायण सद्गुरवे नमः स्वाहा सूर्यादित्यसद्गुरवे नमः स्वाहा षट्स्वरारूढबीजेन षडङ्गं रक्तामुजसंस्थितं सप्ताश्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं प्रणेतारं च श्रीसूर्यनारायणं स्वाहा भूभुवं स्वां मां जनान्तपां सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् परो रजसे सावधो मोमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरो सूर्यात्मा जगतस्तस्तु षश्च निजायन्ते सूर्याद्यज्ञः पर्जन्योऽन्नमात्मा ॐ नमस्ते आदित्याय ॐ त्वमेव केवलं तरतासि विष्णुरसि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं सामासि अथर्वासि त्वमेव सर्वं छन्दोसि स्वाहा ओम आदित्याद् वायुर्जायते आदित्याद् भूमिर्जायते आदित्यादापो जायन्ते ज्योतिर्जायते आदित्याद् व्योमदिशो जायन्ते वेदा जायन्ते आदित्याद् देवा जायन्ते एष एतन्मण्डलं तवति यसावादित्यो ब्रह्मा ओम आदित्योऽन्तःकरणमनोबुद्धिचित्ताहंकाराः आदित्यो वै व्यानसमानो दानापानप्राणाः आदित्यो वै श्रोत्रत्वक्चक्षुरसनानासाः वाक्पाणिपादोपस्थपायुनि शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानगमनानन्दविसर्गाः आनन्दमयो ज्ञानमयो स्वाहा ओम नमो मित्राय भानवे मृत्युर्मां पाहि भ्राजिष्णवे विश्वहेतवे नमः सूर्यो नो दिवस्पातु पार्थिवेभ्यः ओम सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च ओम चक्षुर्नो देवसविता चक्षुर्धाता दधातु नः आदित्याय विद्महे सहस्रकराय धीमहि तन्नः सूर्यः प्रचोदयात् ओम सविता पश्चात्तात् सवितोत्तरात्तात् सविताधरात्तात् सविता न सुवतु सर्वतातिं दीर्घमायुः ओम इत्येकाक्षरं ब्रह्म घृणिरिति द्वे अक्षरे आदित्य इति त्रीण्यक्षराणि ओम घृणिः सूर्यादित्यः ओम घृणिः सूर्यादित्यः सद्गुरवे नमः स्वाहा सद्गुरवे नमः स्वाहा ओम घृणिः सूर्यादित्यः सद्गुरवे नमः स्वाहा ओम घृणिः सूर्यादित्यः सद्गुरवे नमः स्वाहा ओम घृणिः सूर्यादित्यः सद्गुरवे नमः स्वाहा सद्गुरवे नमः स्वाहा आदित्यः सद्गुरवे नमः स्वाहा सूर्यादित्यः सद्गुरवे नमः स्वाहा ओम सूर्यनारायणं देवं सच्चिदानन्दसद्गुरुम् अज्ञानतमनाशाय वन्दे सर्वात्मकं रविम् ओम घृणिः सूर्यादित्यः